संसदः शीतकालीनसत्रे अद्य महत्वपूर्णानि विधायिकार्याणि। लोकसभायाम् ऐषमः बहुराज्यसहकारी सोसाइटी संशोधनविधेयके चर्चा। राज्यसभायां तावत् अनुसूचितजातिजनजातिसंविधानादेशस्य द्वितीयसंशोधनविधेयकम् अवलम्ब्य चर्चायाः उत्तरं प्रदास्यति प्रशासनम्। भारतस्य अध्यक्षतायां मुम्बई-नगरे G20 विकासकार्यसमूहस्य मन्त्रणा। उपवेशनस्य अद्य द्वितीयं दिनमस्ति। नैकेषु महत्वपूर्णविषयेषु चर्चा विधास्यते। वित्तमन्त्रालयस्य अथ भारतीय रिजर्व बैंकस्य प्रतिनिधीनां बेंगलुरुनगरे आयोज्यते सम्मेलनम्। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः अद्य राष्ट्रिय ऊर्जा दक्षता नवाचार पुरस्कारान् प्रदास्यति। ईवी यात्रा पोर्टल इति वेब फलकस्यापि शुभारम्भं करिष्यति। कार्यक्रमः राष्ट्रिय ऊर्जा संरक्षण दिवसावसरे आयोज्यते। प्रधानमन्त्री नरेन्द्र मोदी अद्य प्रमुख स्वामी महाराज शताब्दी महोत्सवस्य उद्घाटन समारोहे सहभागं करिष्यति। अहमदाबादे एकमासं यावत् प्रचल्यमानस्य उत्सवस्य समापनम् अग्रिमे वर्षे जनवरी 15 दिनाङ्कं यावत् भविष्यति। अमेरिकायां समलैंगिक विवाहः वैधः। राष्ट्रपतिः जो बाइडेन समलैंगिक विवाह संरक्षण विधेयकं हस्ताक्षरितवान्। बाइडेन उक्तवान्, विधिना समम् अमेरिका समानतां प्रति समेधितः। क्रोएशिया दलं 3-0 इति अंकान्तरालेन पराजितम्। फीफा विश्वचषके षष्ठवारं स्थानं सुनिश्चितम्। अद्य रात्रौ फ्रांस दलस्य स्पर्धा मोरक्को दलेन समं भविष्यति। अपि च भारत-बांग्लादेश-दलयोः मध्ये निकषस्पर्धा श्रृङ्खलायाः प्रथमः द्वन्द्वः अद्य चटगांव इत्यत्र आरप्स्यते। अधुना KL राहुलः दलनायकः भविष्यति अवलोकयितुं शक्यते। अभिवादये, अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् DD न्यूज़ वार्ता प्रसारणे। अथ वार्ताः। संसदः शीतकालीनसत्रे अद्य नैकेषु महत्वपूर्णेषु विधेयकेषु चर्चा भविष्यति। केन्द्रीय सहकारिता मन्त्री अमित शाह अद्य नवदिल्ल्याम् ऐषमः बहुराज्यसहकारी सोसाइटी इति संशोधनविधेयकं प्रस्तोष्यति। अथ गतदिने अवशिष्टेषु विधेयकेषु अपि चर्चा भविष्यति। अपरत्र राज्यसभायाम् अपि अनेकानि महत्वपूर्णानि विधायिकार्याणि विधास्यन्ते। केन्द्रीय मन्त्री अर्जुन मुण्डा अनुसूचितजाति अनुसूचित जनजाति संविधान आदेशस्य द्वितीयं संशोधन विधेयक प्रस्तावं प्रस्तोष्यति। तत्रैव किरेन् रिजिजुः ऐषमः नवदिल्ली अन्ताराष्ट्रिय माध्यस्थम केन्द्र संशोधन विधेयकम् अनुमोदनार्थं प्रस्तोष्यति। भारतस्य अध्यक्षतायां मुम्बई नगरे आयोज्यमानस्य G20 विकासकार्यसमूहस्य मन्त्रणायाः अद्य द्वितीयं दिनम् अस्ति, यत्र नैकेषु महत्वपूर्णविषयेषु चर्चा विधास्यते। इतः पूर्वं भारतस्य G20 शेर्पा अमिताभकान्तः सम्मेलनस्य समारम्भसत्रं सम्बोधितवान्। तेन डेटा गवर्नेन्स क्वालिटी इंडेक्स इति विषये बलं प्रदत्तम्। उक्तं यत् भारतप्रशासनेन देशे सुष्ठु दत्तसंग्रहणप्रबन्धनद्वारा डेटा गवर्नेन्स क्वालिटी इंडेक्स सदृशाः नैके उपक्रमाः विहिताः सन्ति। तत्रैव वित्तमन्त्रालयस्य अथ भारतीय रिजर्व बैंकस्य प्रतिनिधीनां बेंगलुरुनगरे आयोज्यमानस्य सम्मेलनस्य अपि अद्य द्वितीयं दिनम् अस्ति। वित्तीय प्रकरणानि आलक्ष्य आयोज्यमाने अत्र उपवेशने अद्य अन्ताराष्ट्रिय वस्तु सेवाकरम् अथ समावेशी वित्तीय क्षेत्रम् अधिकृत्य चर्चा विधास्यते। इतः प्राक् मन्त्रणायाः प्रथमे दिने अन्ताराष्ट्रिय स्तरे वित्तीय सन्दर्भे परिष्कारम् अथ वित्तस्य उपलब्धता विषये विचारविमर्शः विहितः। देशे अद्य राष्ट्रिय ऊर्जा संरक्षण दिवसः आमान्यते। अस्य उद्देश्यम् ऊर्जा दक्षतायां संरक्षणे च देशस्य उपलब्धीनां प्रदर्शनम् अस्ति।
राष्ट्रपतिः द्रौपदी मुर्मुः अद्य राष्ट्रियोर्जा संरक्षण दिवस समारोहे मुख्यातिथिः भविष्यति। राष्ट्रपतिः राष्ट्रियोर्जा दक्षता नवाचार पुरस्कारस्य राष्ट्रिय कला प्रतियोगितायाः विजेतृणः सम्मानयिष्यति। अवसरेऽस्मिन् विद्युत वाहन यात्रा इत्यस्य ई-मञ्चम् अपि लोकार्पयिष्यति। केन्द्रीय विद्युत नवीकरणीयोर्जा मन्त्री आर.के. सिंहः अपि समारोहं सम्बोधयिष्यति। समारोहे विद्युत उद्योग राज्यमन्त्री कृष्णपालः, विद्युत मन्त्रालयस्य सचिवः आलोककुमारः अपि सम्मिलितौ भविष्यतः। प्रधानमन्त्री नरेन्द्र मोदी अद्य अहमदाबादे प्रमुख स्वामी महाराज वर्यस्य शताब्दी महोत्सवम् उपलक्ष्य आयोक्ष्यमाणे कार्यक्रमस्य उद्घाटन समारोहे सहभागं करिष्यति। प्रमुख स्वामी महाराज वर्यः एकः मार्गदर्शकः अथ गुरुः आसीत्, यो हि न केवलं भारतस्य प्रत्युत विश्वस्य अनेकेषां जनानां जीवनं सम्प्रेरितवान्। आध्यात्मिक गुरुरूपेण सः जगति सम्मानं प्रशंसां च प्राप्तवान्। तदीयं जीवनम् अध्यात्मस्य मानवतायाः च सेवायै समर्पितम् आसीत्। BAPS स्वामीनारायण संस्थायाः शीर्षत्वेन प्रमुखः स्वामी महाराजवर्यः लक्षाधिकानां जनानां कल्याणं विहितवान् अथ सांस्कृतिक सामाजिक आध्यात्मिक गतिविधिद्वारा जनान् सम्प्रेरितवान्। महामहिम्नः प्रमुखस्य स्वामी महाराजवर्यस्य जन्मशताब्दी वर्षम् उपलक्ष्य सम्पूर्णे विश्वे जनाः उत्सवम् आमानयन्ति। आवर्षं प्रचल्यमानानां विश्वव्यापी समारोहाणां समापनं प्रमुख स्वामी महाराज शताब्दी महोत्सवे भविष्यति, यस्य मुख्यम् उत्तरदायित्वं BAPS शाहीबागे स्थितं स्वामीनारायण मन्दिरं निभालयति। एषा BAPS स्वामीनारायण संस्था वैश्विक मुख्यालयत्वेन वर्तते। एकमासात्मकः अयम् उत्सवः दिसम्बर् 15 दिनाङ्कतः जनवरी 15 दिनाङ्कपर्यन्तम् अहमदाबादे आयोजयिष्यते। अवधेयं यत् BAPS स्वामीनारायण संस्थायाः स्थापना गतशताब्द्याः सप्तमे वर्षे विहिता आसीत्, यस्य उद्देश्यं विश्वासस्य एकतायाः अथ निःस्वार्थसेवायाः मूल्यानां संरक्षणम् अस्ति। संसद भवन परिसरे भारतीय जनता पार्टीति संसदीय दलस्य अद्य उपवेशनं भविष्यति। अत्र प्रधानमन्त्री नरेन्द्र मोदी अथ भाजपा दलस्य समेऽपि सांसदाः सम्मिलिताः भविष्यन्ति इति सम्भावना अस्ति। गुजरात विधानसभा निर्वाचने भाजपा दलेन प्रचण्ड जयः अधिगतः इति ध्यात्वा भाजपा दलस्य सांसदाः प्रधानमन्त्रिणः नरेन्द्र मोदिनः स्वागतं कर्तुं शक्नुवन्ति। संसदीय दलोपवेशने अत्र संसदः शीतकालीन सत्रस्य अवशिष्टेषु दिनेषु दलस्य रणनीतिम् अवलम्ब्य अपि चर्चायाः सम्भावना अस्ति। विदेशमन्त्री डॉक्टर एस जयशंकरः अमेरिका यात्रावधौ अद्य महत्वपूर्ण मन्त्रिस्तरीयोपवेशने भागग्रहणं करिष्यति। विदेशमन्त्री भारतस्य अध्यक्षतायां संयुक्तराष्ट्रसुरक्षापरिषदः उच्चस्तरीय कार्यक्रमेषु परिष्कृत बहुपक्षवादाय नूतनदिशि इति विषये कार्यक्रमस्य अध्यक्षतां करिष्यति। तत्रैव श्वः विदेशमन्त्री आतङ्कवाद निवारण विषयं चर्चयिष्यति। उभावपि विषयौ भारताय प्रमुख प्राथमिकतारूपेण स्तः। यात्रावधौ डॉक्टर जयशंकरः संयुक्तराष्ट्रमुख्यालये महात्मगान्धिनः प्रतिमायाः अनावरणम् अपि करिष्यति। अमेरिका देशस्य राष्ट्रपतिः जो बाइडेन समलैंगिक विवाहाय संरक्षण विधेयके हस्ताक्षरं कृतवान्। अनेन विधेयकेन समलैंगिक समुदायः परस्पर विवाहाय अनुमतिः अवाप्नोत्। अमेरिकी गायकः सिंडी लॉपरः समलैंगिक विवाह विधेयके राष्ट्रपतेः जो बाइडेन इत्येतस्य आभारं प्रकटयितुं व्हाइट हाउस इत्यत्र गतवती। सिंडी लॉपरः उक्तवती यत् एतत् विधेयकम् आलक्ष्य समलैंगिक समुदाये अति प्रसन्नता अस्ति। कतर देशे फीफा विश्व चषक स्पर्धायाम् अद्य द्वितीये उपान्त्यचक्रे फ्रांस मोरक्को दलयोः मध्ये द्वन्द्वः भविष्यति। एषः द्वन्द्वः अल बायत् क्रीडाङ्गणे क्रीडिष्यते।
भारत बांग्लादेश दलयोः मध्ये निकष स्पर्धा श्रृंखलायाः प्रथमः द्वन्द्वः अद्य चटगांव इत्यत्र आरप्स्यते। भारतीय दलम् इतः पूर्वं बांग्लादेशात् द्वितीय श्रृंखलां 2-1 इत्यङ्कैः भारतं पराजितम्। तत्र अङ्गुष्ठाघातेन भारतीय दलनायकः रोहितः शर्मा प्रथमे द्वन्द्वे न भविष्यति। अधुना केएल राहुलः शुभमन गिलः अद्य क्रीडकरूपेण अवलोकयितुं शक्येते। एतत् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।